ओम नमो देव्ये महादेव्ये शिवाय सहस्रं नमः। नमः प्रकृते भद्राय नेताः प्रताः स्वतां रौद्राय नमो नित्याय गौरीधात्रे नमो नमः। ज्योत्स्नाय चेन्द्ररूपिण्ये सखायै शतं नमः। कल्याण्ये प्रणतां वृद्धे शुद्धे कर्मो नमो नमः। नैरत्ये भूवृतां लक्ष्मी सर्वाण्येते नमो नमः। दुर्गाय दुर्गपाराय साराय सर्वकारिण्यै ख्याते तथविष्णाय धूम्राय शतं नमः। अतिसम्यादिरुद्राय नितात्तस्यै नमो नमः। नमो जगत्प्रतिष्ठाय दिव्यकृते नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्ददा नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चिदारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चान्द्रूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विष्णुरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तरूपेण संस्था नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां च अखिलेषु या भूतेषु सततं तस्य व्याप्तिरिभ्ये नमो नमः। चित्रूपेण याज्ञस्नामि तद्व्याप्या स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सुरैः पूर्वमविष्टसंशया तथा सुरेन्द्रेण दिनेश सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि विहन्तु जावदा यासां व्रतं चोद्यतदैत्यदाविदै रश्माभिरीशा च सुरे नमस्यते या च स्मता तत्क्षणमेव हन्ति न सर्वपदभक्तिविनम्र